रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति स्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति स्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति
स्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति स्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति स्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति स्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति ॐ
रामस्कंदं हनुमन्तं वैनतेयं मृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति विष्णु पत्नी।
पर्वतस्तनमण्डले
शार
लभते विद्यां विद्यां तर्क व्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुः क्षयं याति महाप्रज्ञा प्रजायते। यमिदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वाच क्रोध
रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कंदं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति
स्कंदं हनुमन्तं वैनतेयं वृकोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं वृकोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति रामस्कन्दं हनुमन्तं वैनतेयं भृगोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति
रामस्कंदं हनुमन्तं वैनतेयं वृकोदरं शयनयः स्मरे नित्यं दुःस्वप्नं तस्य नश्यति समुद्र वसने देवी
शत्रुभयंकरी
प्रज्ञा प्रजायते।
You are listening to Mahakatha Meditation Mantras, the world's most loved source for healing meditation mantras for peace, positive energy, and abundance.